ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಶ್ರೀ ಪದ್ಮ ಕಮಲ ತ್ರಿಲೋಕೇಶ್ವರಿ ಕ್ಷೀರಾಬ್ಧಿಸುತ ವಿರಂಚಿ ಜನನಿ ವಿದ್ಯಾ ಸರೋಜಾಸನ ಅನ್ನುವುದು ಲಕ್ಷ್ಮೀತಾಯಿಯ ಹೆಸರುಗಳು. ಇಂದು ನಾವು ಈ ಹೆಸರುಗಳನ್ನೊಳಗೊಂಡ ಲಕ್ಷ್ಮೀತಾಯಿಯ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಕೇಳುವ. ಈ ಮಂತ್ರದ ಹೆಸರು ಶ್ರೀ ಪದ್ಮಾ ಕಮಲಾ ಮಂತ್ರ. ಈ ಮಂತ್ರವನ್ನು ಭದ್ರಲಕ್ಷ್ಮೀ ಸ್ತವಂ ಅನ್ನುವ ಸ್ತೋತ್ರದಿಂದ ತೆಗೆದುಕೊಳ್ಳಲಾಗಿದೆ. ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಕೇಳಿದ್ರೆ ಲಕ್ಷ್ಮೀತಾಯಿಯ ಆಶೀರ್ವಾದದಿಂದ ಧನಲಾಭವಾಗ್ತದೆ, ವ್ಯಾಪಾರ ವೃದ್ಧಿಯಾಗ್ತದೆ, ಸಾಲಬಾಧೆ ದೂರವಾಗ್ತದೆ, ದರಿದ್ರತೆ ಕಳೆದು ಹೋಗುತ್ತದೆ ಮತ್ತು ಪ್ರಸನ್ನತೆ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ. ಈ ಮಂತ್ರದಲ್ಲಿ ವಿರಂಚಿ ಜನನಿ ಅನ್ನುವ ಶಬ್ದ ಬಂದಿದೆ. ವಿರಂಚಿ ಅಂದ್ರೆ ಬ್ರಹ್ಮದೇವರು ಅಂತ. ಕೆಲವು ಶಾಸ್ತ್ರಗಳ ಪ್ರಕಾರ ಮಹಾಲಕ್ಷ್ಮಿ ತಾಯಿಯನ್ನು ಜಗನ್ಮಾತೆ ಎಂದು ಕೂಡ ಕರೆಯುತ್ತಾರೆ. ಹಾಗಾಗಿ ಅವರಿಂದಲೇ ಎಲ್ಲ ದೇವಿ ದೇವತೆ ಮತ್ತು ದೇವರು ಹುಟ್ಟಿರುವುದು. ಹಾಗಾಗಿಯೇ ಅವರನ್ನು ವಿರಂಚಿ ಜನನಿ ಎಂದು ಕೂಡ ಕರೆಯಲಾಗುತ್ತದೆ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ ಸಾರ್ವಭೌಮ ಎಂದರೇನು ಅಂತ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಡಿ ಸಾರ್ವತ್ರಿಕ. ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ವಾಸುದೇವ್ ನಾಯಕ್. ವಾಸುದೇವ್ ಅವರೇ, ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಭಕ್ತಿಯಿಂದ ಕೇಳಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಸ್ತವ ಎಂದರೇನು? ಎ ಹೊಗಳುವುದು, ಬಿ ಸ್ಮರಿಸುವುದು, ಸಿ ಭಜಿಸುವುದು, ಡಿ ಕೊಡುವುದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಶ್ರೀ ಪದ್ಮಾ ಕಮಲಾ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಕಮಲಾಯೇ ನಮಃ ಅಂತ ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ಶ್ರೀ ಪದ್ಮಾ ಕಮಲಾ ಮುಕುಂದ ಮಹಿಷಿ ಲಕ್ಷ್ಮೀಸ್ತ್ರಿಲೋಕೇಶ್ವರಿ ಮಾ ಕ್ಷೀರಾಬ್ಧಿಸುತಾ ವಿರಂಚಿ ಜನನಿ ವಿದ್ಯಾ ಸರೋಜಾಸನಾ. ಶ್ರೀ ಪದ್ಮಾ ಕಮಲಾ ಮುಕುಂದ ಮಹಿಷಿ ಲಕ್ಷ್ಮೀಸ್ತ್ರಿಲೋಕೇಶ್ವರಿ ಮಾ ಕ್ಷೀರಾಬ್ಧಿಸುತಾ ವಿರಂಚಿ ಜನನಿ ವಿದ್ಯಾ ಸರೋಜಾಸನಾ. ಶ್ರೀ ಪದ್ಮಾ ಕಮಲಾ ಮುಕುಂದ ಮಹಿಷಿ ಲಕ್ಷ್ಮೀಸ್ತ್ರಿಲೋಕೇಶ್ವರಿ ಮಾ ಕ್ಷೀರಾಬ್ಧಿಸುತಾ ವಿರಂಚಿ ಜನನಿ ವಿದ್ಯಾ ಸರೋಜಾಸನಾ. ಶ್ರೀ ಪದ್ಮಾ ಕಮಲಾ ಮುಕುಂದ ಮಹಿಷಿ ಲಕ್ಷ್ಮೀಸ್ತ್ರಿಲೋಕೇಶ್ವರಿ ಮಾ ಕ್ಷೀರಾಬ್ಧಿಸುತಾ ವಿರಂಚಿ ಜನನಿ ವಿದ್ಯಾ ಸರೋಜಾಸನಾ. ಶ್ರೀ ಪದ್ಮಾ ಕಮಲಾ ಮುಕುಂದ ಮಹಿಷಿ ಲಕ್ಷ್ಮೀಸ್ತ್ರಿಲೋಕೇಶ್ವರಿ ಮಾ ಕ್ಷೀರಾಬ್ಧಿಸುತಾ ವಿರಂಚಿ ಜನನಿ ವಿದ್ಯಾ ಸರೋಜಾಸನಾ. ಶ್ರೀ ಪದ್ಮಾ ಕಮಲಾ ಮುಕುಂದ ಮಹಿಷಿ ಲಕ್ಷ್ಮೀಸ್ತ್ರಿಲೋಕೇಶ್ವರಿ ಮಾ ಕ್ಷೀರಾಬ್ಧಿಸುತಾ ವಿರಂಚಿ ಜನನಿ ವಿದ್ಯಾ ಸರೋಜಾಸನಾ. ಶ್ರೀ ಪದ್ಮಾ ಕಮಲಾ ಮುಕುಂದ ಮಹಿಷಿ ಲಕ್ಷ್ಮೀಸ್ತ್ರಿಲೋಕೇಶ್ವರಿ ಮಾ ಕ್ಷೀರಾಬ್ಧಿಸುತಾ ವಿರಂಚಿ ಜನನಿ ವಿದ್ಯಾ ಸರೋಜಾಸನಾ. ಶ್ರೀ ಪದ್ಮಾ ಕಮಲಾ ಮುಕುಂದ ಮಹಿಷಿ ಲಕ್ಷ್ಮೀಸ್ತ್ರಿಲೋಕೇಶ್ವರಿ ಮಾ ಕ್ಷೀರಾಬ್ಧಿಸುತಾ ವಿರಂಚಿ ಜನನಿ ವಿದ್ಯಾ ಸರೋಜಾಸನಾ. ಶ್ರೀ ಪದ್ಮಾ ಕಮಲಾ ಮುಕುಂದ ಮಹಿಷಿ ಲಕ್ಷ್ಮೀಸ್ತ್ರಿಲೋಕೇಶ್ವರಿ ಮಾ ಕ್ಷೀರಾಬ್ಧಿಸುತಾ ವಿರಂಚಿ ಜನನಿ ವಿದ್ಯಾ ಸರೋಜಾಸನಾ. ಶ್ರೀ ಪದ್ಮಾ ಕಮಲಾ ಮುಕುಂದ ಮಹಿಷಿ ಲಕ್ಷ್ಮೀಸ್ತ್ರಿಲೋಕೇಶ್ವರಿ ಮಾ ಕ್ಷೀರಾಬ್ಧಿಸುತಾ ವಿರಂಚಿ ಜನನಿ ವಿದ್ಯಾ ಸರೋಜಾಸನಾ. ಶ್ರೀ ಪದ್ಮಾ ಕಮಲಾ ಮುಕುಂದ ಮಹಿಷಿ ಲಕ್ಷ್ಮೀಸ್ತ್ರಿಲೋಕೇಶ್ವರಿ ಮಾ ಕ್ಷೀರಾಬ್ಧಿಸುತಾ ವಿರಂಚಿ ಜನನಿ ವಿದ್ಯಾ ಸರೋಜಾಸನಾ. ಶ್ರೀ ಪದ್ಮಾ ಕಮಲಾ ಮುಕುಂದ ಮಹಿಷಿ ಲಕ್ಷ್ಮೀಸ್ತ್ರಿಲೋಕೇಶ್ವರಿ ಮಾ ಕ್ಷೀರಾಬ್ಧಿಸುತಾ ವಿರಂಚಿ ಜನನಿ ವಿದ್ಯಾ ಸರೋಜಾಸನಾ. श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मीस्त्रिलोकेश्वरी। मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मीस्त्रिलोकेश्वरी। मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मीस्त्रिलोकेश्वरी। मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मीस्त्रिलोकेश्वरी। मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मीस्त्रिलोकेश्वरी। मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मीस्त्रिलोकेश्वरी। मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मीस्त्रिलोकेश्वरी। मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मीस्त्रिलोकेश्वरी। मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मीस्त्रिलोकेश्वरी। मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मीस्त्रिलोकेश्वरी। मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मीस्त्रिलोकेश्वरी। मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मीस्त्रिलोकेश्वरी। मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मीस्त्रिलोकेश्वरी। मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मीस्त्रिलोकेश्वरी। मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मीस्त्रिलोकेश्वरी। मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मीस्त्रिलोकेश्वरी। मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मीस्त्रिलोकेश्वरी। मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मीस्त्रिलोकेश्वरी। मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मीस्त्रिलोकेश्वरी। मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मीस्त्रिलोकेश्वरी। मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मीस्त्रिलोकेश्वरी। मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी। मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी। मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी। मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी। मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी। मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी। मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी। मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी। मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी। मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी। मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी। मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी। मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी। मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी। मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मीस्त्रिलोकेश्वरी। मा क्षीराब्धिसुता विरञ्चि जननी विद्या सरोजासना।